एकोन पंचाशम संभाषणम यात्रा चिटिका रक्षणम। महेश अद्य आरक्षणार्थं रेलयान निस्थानकं गच्छतु। द्वयोः हरिद्वार गमनाय यात्रा चिटिकां आनयतु। आर्य अद्य मया सह बालाचार्यः अपि आगच्छति। आवाम ततः शिवाजी नगरं गच्छावः। अद्य कार्यालय कार्यं नास्ति वा? कदा आगच्छतः? रात्रौ आगच्छावः। शिवाजी नगरे कः अस्ति? बालाचार्यं किमर्थं नयति? शिवाजी नगरे मम भगिनी अस्ति। मम भगिनी बालाचार्यस्यापि बन्धुः। अतः सा उक्तवती बालाचार्यमपि आनयतु इति। अतः तत्र गच्छावः। तत्र कोऽपि विशेषः अस्ति किम्? मम आवुत्तस्य किञ्चित् अस्वास्थ्यम् इति। अतः तत्र गत्वा तं दृष्ट्वा आगच्छावः। भवतु, कार्यविषये चिन्तयताम्। शीघ्रं गत्वा आगच्छताम्।